सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनं उज्जैन्यं महाकालं तारण्यमलेश्वरं परल्यां वैद्यनाथं च डाकिन्यं भीमशङ्करं सेतुवन्दे तु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं गृष्णेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठन्नर सप्तजन्मकृतं पापं स्मरणेन विनश्यति। ॐ नमः शिवाय नमः नरविदेश्वर भगवान् नमो नमः सांब सदाशिवाय नमो नमः। ॐ नमः